गणेशपुराणं क्रीडाखण्ड त्रयशीतितमोऽध्यायः। गृधासुरस्य वधः। कवच शुक्लचन्द्र इव ब्रह्मन् ववृधे स दिने दिने ततो हिमालयप्रायाच्छ्रुत्वा गौरीसुतं शुभम् अलङ्कारान् समादाय मूल्यरत्नसमन्वितान् अजिरेतं निरीक्ष्यैव धावयित्वा ययौ सुता आलिलिङ्गमुदा गौरो बहुकालागतं च तम् आनन्दाश्रूणि सामुञ्चत् सोऽपि सा तं ततो वदत्। गौरी उवाच कथं तिष्ठुरतां यातो वृत्तान्तं मम कर्हि चेत् न गृह्णासि न वा स्वीयं प्रेषयस्यापि निर्दय। हिमवानुवाच सत्यं वदसि गौरी त्वं कण्ठे प्राणा मम स्थिताः अतस्त्वद्दर्शनाकाङ्क्षी प्राप्तोऽहं हरवल्लभे। वत्सेधेनो मनो यद्वत् तद्वत् त्वयि मनो मम। कवच एवमाकर्ण्य तद्वाक्यं स ददावासनं शुभम्। उपवेष्टो ब्रवीद्वाक्यं पुनर्गिरिवरसुता श्रुतो नारदवाक्येन पुत्रस्ते परमाद्भुतः। ततस्तं द्रष्टुमायातः सर्वविघ्नहरं शुभम्। कवच पार्वती बालमादाय पितुरङ्केऽन्यवेशयत् सोऽलङ्कारैरलङ्कृत्य महिमानं ततो ब्रवीत्। स उवाच अयं बालो महामायः करिष्यति मयिमिमाम् निष्कण्टकां यथा चन्द्रः शीतलां स्वकरैरिमाम् अयं देव गणान् सर्वान् स्वस्थाने स्थापयिष्यति। करिष्यत् यङ्घ्रिसेवां ते शिशोरस्य मुनीश्वराः एतस्य सर्वरूपाणि स्थावराणि चराणि च। अयमेव सदा ध्येयो ब्रह्मादीनां सहस्रदृक् सहस्राङ्घ्री सर्वजगत्कारणानां च कारणम्। सहस्रास्योऽनन्तमूर्तिः समष्टिव्यष्टिरूपवान् त्रैलोक्ये नेदृशो बालो दृष्टा क्वापि शुभायवान्। अहं तन्मयतां यातो दृष्ट्वा तत्पादपङ्कजं यथाम्भसि पयक्षिप्तं याति तन्मयतां क्षणात्। अस्य यत्नं कुरु शुभे निधिरेश पुरातनः। कवच मस्तके मुक्कुटं चास्य स्वाङ्गदे भुजयोरपि पङ्कजं हृदि श्रुत्योश्च कुण्डले रत्न
रत्नभूषिते कटिसूत्रकटौचाङ्घ्र्योर्महार्हा क्षुद्रघण्टिकाः एवं दत्त्वा भूषणानि नामचक्रे शुभं गिरिः हेरम्बेति महाविघ्नहरं भक्तभयप्रदम् ततो भुक्त्वा गृहीत्वाज्ञां ययौ स्वस्थानमादिरात् एकस्मिन् दिवसे बालश्चिक्रीड निजमन्दिरे गृध्रासुरो गृध्ररूपी महाबलपराक्रमः पक्षवातेन यस्याद्रिचयश्चूर्णत्वमीवान् गण्डशैलाश्च वृक्षाश्च पादाघातेन तस्य च सपक्षच्छायया बालम् आच्छाद्य केभ्रमत्तदा नयनानि च सर्वेषां पक्षाघातरजकणैः आच्छादयन् महाशब्दैः श्रोत्रे वधीरतामियेत् ततश्चञ्च्वातु तं बालं गृहीत्वा गृध्रपुङ्गवः व्योममार्गं गतो दूरं गरुडभुजगं यथा बभ्राम गगने दुष्टो जानन् बालपराक्रमम् ततो पश्येद् गिरिसुता बालकुत्र कुतो गतः नापश्यश्च त्वरितं तु ततः शोकाकुलभवत् केन नीतो मम सुतो दुष्टेन च दुरात्मना उपविष्टा ततो पश्येत् व्योम्नि गृध्रमुखे सुतम् मूर्छितपतिता भूमौ धावेति चाब्रवीत् मम प्राणा गमिष्यन्ति विना पुत्रं सुरेश्वर कथं मम परिव्योम पतितं शङ्कर कथम् नैष्ठुर्यं परमं प्राप्तो मय्येव जगदीश्वरः द्वादशाब्दं तपस्तप्तं निराहारतया मया करुणाब्धि स्वप्रकाशोऽवतीर्णोऽभून्ममालयम् स गतो निधिरूपो मे भाग्याय पापसञ्चयात् गते बाले गतं सर्वं सुखमात्यन्तिकं मम कवच एवं तस्यां तु शोचन्त्यां शुशोचुस्तत्सखीजनाः ततस्ते तत्समाधानं चक्रुर्ज्ञानेन युक्तिभिः अनादिनिधने बाले न शोकं कर्तुमर्हसि स्वप्रकाशेऽवतीर्णे ते बह्वनुष्ठानयोगतः कुत्र वा मृण्मयी मूर्तिश्चेतनामगमद्वद स्थिरा भव क्षणेन त्वं स्थिरा भव क्षणेन त्वं द्रक्ष्यसे स्वसुतं शुभे अन्तःकस्यान्तको बालः पुनरेष्यति निष्ठया सखीजने वदत्येवं तावत् बालस्वमुष्टिना दधार चञ्चु बलवान् यथा श्वासो न निर्ययो
श्वासरोधाद्गतासुः गृध्रस्तेन समन्वितः निपपात महीपृष्ठे वज्राहत इवाचलः पतमानो गृध्रदेहो 10 योजन विस्तृतः चूर्णयामास गेहाणि तच्चित्रमभवद्भृशम् चैत्यवृक्षेषु भग्नेषु ययुपक्षे गणादिशः ततो दृष्ट्वा तु तं बालम् अवदत्स सखीगणः अयमक्षतदेहस्थो पतितो गिरिजासुतः कवच श्रुत्वेथं वचनं तस्य त्वरिता बालमाददे गौरीनिधाय हृदये परमानन्दमाप च आश्चर्यं परमं प्राप्य ददौ दानान्यनेकशः गतमस्य मारिष्टमग्रेण स्यादिति द्विज नमस्कृत्य द्विजान् प्रायान् मन्दिराभ्यन्तरं शिवा 10 योजन विस्तारः क्वासुरो बलवत्तरः क्व बालकोमलतनोर्लघुरूपो जघानतम् एतावतो बलमिदम् अग्रे किं वा करिष्यति इत्युवाच सखीं गौरी स्तनपानं ददौ मुदा अयं लघुर्न मन्तव्यो यथा वह्नि कणोदयेत् महान्तं काष्ठनिचयं तथानेन हतोऽसुरः ततस्तद्देहखण्डानि गणादूरे निचिक्षिपुः शृणोयात् इदमाख्यानं सोऽसुरैर्नाभिभूयते शृणोयादिदमाख्यानं सोऽसुरैर्नाभिभूयते इति श्रीगणेशपुराणे क्रीडाखण्डे 83तमोऽध्यायः।